श्री भगवान श्री भगवान उवाच उवाच लोके लोके अस्मिन अस्मिन द्वि द्वि विधा विधा निष्ठा निष्ठा पुरा पुरा प्रोक्ता प्रोक्ता मया मया अनघ अनघ ज्ञानयोगेन ज्ञानयोगेन साङ्ख्यानां साङ्ख्यानां कर्मयोगेन कर्मयोगेन योगिनां योगिनां श्रीभगवानुवाच श्रीभगवानुवाच लोकेस्मिन् द्विविधा निष्ठा लोकेस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ पुरा प्रोक्ता मयानघ ज्ञानयोगेन साङ्ख्यानाम् ज्ञानयोगेन साङ्ख्यानाम् कर्मयोगेन योगिना कर्मयोगेन योगिनाम् श्रीभगवानुवाच श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानाम् कर्मयोगेन योगिनाम् ज्ञानयोगेन साङ्ख्यानाम् कर्मयोगेन योगिनाम् श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानाम् कर्मयोगेन योगिनाम् श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्तामयानघ ज्ञानयोगेन साङ्ख्यानाम् Karma yogena yoginam The Lord said, O sinless one, the two paths leading to enlightenment were previously explained by me, the path of knowledge for those inclined towards contemplation and the path of work for those inclined towards action. Bhagavantanu helidanu, O Papa ಜ್ಞಾನೋದಯಕ್ಕೆ ಕಾರಣವಾಗುವ ಎರಡು ಮಾರ್ಗಗಳನ್ನು ನಾನು ಹಿಂದೆ ವಿವರಿಸಿದ್ದೇನೆ ಜ್ಞಾನದ ಮಾರ್ಗ ಚಿಂತನೆಯ ಕಡೆಗೆ ಒಲವು ತೋರುವವರಿಗೆ ಮತ್ತು ಕಾರ್ಯದ ಕಡೆಗೆ ಒಲವು ತೋರುವವರಿಗೆ ಕೆಲಸದ ಮಾರ್ಗ न न कर्मणाम कर्मणाम अनारंभान अनारंभान नैष्कर्म्यम नैष्कर्म्यम पुरुषः पुरुषः अश्नुते अश्नुते न न च च सन्यसना�, सन्यसनात् सन्यसनात् एव आव, एव आव, सिद्धिम् सिद्धिं गच्छति समधिगच्छति गच्छति न कर्मणामनारम्भान् न नैष्कर्म्यं पुरुषोष्णुते नैष्कर्म्यं पुरुषोष्णुते न च सन्न्यसनादेव न च सन्न्यसनादेव सिद्धिं समधिगच्छति सिद्धिं समधिगच्छति न कर्मणामनारम्भान् नैष्कर्म्यम् पुरुषोऽष्णुते न कर्मणामनारम्भान् न च सन्यसनादेव सिद्धिं समधिगच्छति न च सन्यसनादेव सिद्धिं समधिगच्छति न कर्मणामनारम्भान् नैष्कर्म्यं पुरुषोश्नुते न च सन्यसनादेव न कर्मणारम्भान् नैष्कर्म्यं पुरुषोष्णुते न च सन्यसनादेव सिद्धिं समधिगच्छति वन् केनाट् अचीव् फ्रीडम् कार्मिक् बै नियर्ली वर्क् ನಾರ್ ಕ್ಯಾನ್ ಒನ್ ಅಟೇನ್ ಪರ್ಫೆಕ್ಷನ್ ಆಫ್ ನಾಲೆಜ್ ಬೈ ಮಿಯರ್ ಫಿಸಿಕಲ್ ರೆನಸಿಯೇಷನ್ ಕೇವಲ ಕೆಲಸದಿಂದ ದೂರವಿರುವುದರಿಂದ ಕರ್ಮದ ಪ್ರತಿಕ್ರಿಯೆಗಳಿಂದ ಮುಕ್ತಿ ಹೊಂದಲು ಸಾಧ್ಯವಿಲ್ಲ ಅಥವಾ ಕೇವಲ ದೈಹಿಕ ಪರಿತ್ಯಾಗದಿಂದ ಜ್ಞಾನದ ಪರಿಪೂರ್ಣತೆಯನ್ನು ಪಡೆಯಲು ಸಾಧ್ಯವಿಲ್ಲ ना ना ही ही कश्चित कश्चित क्षणम क्षणम आपि आपि जातु जातु तिष्ठति तिष्ठति अकर्म अकर्म कृत कृत कार्यते कार्यते हि हि अवशः अवशः कर्म कर्म सर्वह सर्वह प्रकृति प्रकृति जय ही जय ही गुण ही गुण ही नहीं कश्चि क्षण नहीं कश्चि क्षण जातु तिष्ठत्य कर्म जातु तिष्ठत्य कर्म कार्यते ह्यवशः कर्म कार्यते ह्यवशः कर्म सर्वः प्रकृतिजैर्गुणैः सर्वः प्रकृतिजैर्गुणैः न हि कश्चित् क्षणमपि जातु तिष्ठत् त्यकर्म कृत नहि कश्चित् क्षणमपि जातु तिष्ठत्यकर्म कृत कार्यते ह्यवशः कर्म सर्वः प्रकृतिजैर्गुणैः कार्यते ह्यवशः कर्म सर्वः प्रकृतिजैर्गुणैः नहि कश्चित् क्षणमपि जातु तिष्ठत्यकर्म कर्म, कर्म सर्वप्रकृतिजैर्गुणैः नहि कश्चित् क्षणमपि जातु तिष्ठत्यकर्म कृत

ವಾಸ್ತವವಾಗಿ ಎಲ್ಲ ಜೀವಿಗಳು ತಮ್ಮ ತಮ್ಮ ಭೌತಿಕ ಪ್ರಕೃತಿಯಿಂದ ಉಂಟಾದ ಗುಣಗಳಿಂದ ಕಾರ್ಯಕ್ಕೆ ಪ್ರಚೋದಿಸಲ್ಪಡುತ್ತವೆ ಇಲ್ಲಿ ಗುಣಗಳು ಎಂದರೆ ಸತ್ವ ರಜೋ ತಮಸ್ಸಿನ ತ್ರಿಗುಣಗಳನ್ನು ಕುರಿತಾಗಿ